वज्रभञ्जनामेनं लोकां
वचं स्मरेत् अव्याहनान्य सर्वत्र लभते जयमङ्गलम् आविष्टवान् यथा स्वप्ने राम रक्ष्यामि मां भरान् तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामं कल्पवृक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभु तरुणो रूपसम्पन्नो सुकुमारो महाबलो कुण्डलीकविशालाक्षो चिरकृष्णाजिनाम्बरो फलमूलाशिनो आगसज्जधनुषा ऋषिस्पृशा वक्षया शुभनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा भद्रा सदैव गच्छताम् सन्नद्धकवची खड्गी चापवानरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तमेयपराक्रमः इत्येतानि च वैनित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधावृतं पुण्यं सम्प्राप्नोति न संशयः रामं दूत्वा कलश्यामं परमांशं पीतवाससं स्तुवन्ति नामभिर्दिव्यैः न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणाकरं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसङ्गं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणायं रामाय रामभद्राय राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा रामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मद्विका रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पूर्वतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्दं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं श्वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवति जानां अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभियता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं श्रीरामनाम वरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु।